Welcome to EPG Pathashala. EPG Pathashalayaam Bhavatam Samesham Hardam Swagatam Vyaharami. Aham B.V. Venkataramanah Karnataka Samskrita Vishwavidyalaye Sahacharyapade Karyam Kurvanah Adya Bhavatam Puratah Shakti Prakaranam Adhikriptya Kinchid Upasthapayatum Ihagatosmi. ऐभो छात्राः शक्ति प्रकरणम् अधिकृत्य प्रवृत्ते प्रथमे पाठे शक्तिग्रहः कुत्र कारणं भवति किं तस्य स्वरूपं तद्विषये नैयायिकानां वैयाकरणैकदेशिनां च किं मतमिति विस्तरेण प्रपञ्चितं भवद्भिः छात्रैः सर्वैः अवबुद्धञ्च। ईश्वरेच्छा शक्ति इति नैयायिकमतम् अर्थबोधकत्व सामर्थ्यमेव शक्ति इति वैयाकरणैकदेशिनां मतम् एवं रीत्या विद्यमानानि मतान्तराणि निरस्य वाच्यवाचक भावापरपर्याय पदपदार्थयोः सम्बन्धान्तरमेव शक्तिरिति नागेशः स्वसिद्धान्तं प्राकटयत्। एतत् विगते पाठे विस्तरेण निरूपितञ्च भवद्भिः छात्रैः सम्यक् अवगतञ्च। पाठेऽस्मिन् तादृशीं शक्तिं किं ग्राहयति अर्थात् शक्तिग्रहजनकं किं भवति इति निर्णीयते। घटादिपदानां कम्बुग्रीवादिमत्सु शक्तेः सत्त्वेपि संस्कृत अनभिज्ञः कश्चन पुरुषः ऐदं प्राथम्येन घटमानयेति वाक्यं शृणोति चेदपि तस्य शाब्दबोधो न जायते। यतोहि घटपदं कम्बुग्रीवादिमतिशक्तम् इति शक्तिग्रहः तस्य नास्ति। तस्मात् तेन अनुभवेन किं निर्णीयते गृहीतशक्तिकस्यैव पुरुषस्य शाब्दबोधः अनुभवसिद्धः इति पुरुषाणां शक्तिग्राहकं किमिति निर्णेतव्यम्। अतः पाठोऽयं प्रवृत्तः। अद्यतनपाठस्य विषयः अयमेव। अतः अस्य पाठस्य शीर्षकमपि शक्तिग्राहकनिर्णयः इति लिखितम्। एतावत्पर्यन्तम् उपोद्घातरूपेण यदुक्तमस्ति तच्छ्रुतवतां छात्राणां किमस्य पाठस्य उद्देश्यम् इति विशिष्य वक्तव्यस्य आवश्यकतैव नास्ति। स्वयमेव जानन्ति यत् शक्तिग्राहकनिरूपणमेव अस्य पाठस्य उद्देश्यमिति। यद्यपि शक्तिग्राहकाणि दर्शनान्तरे प्रसिद्धानि वर्तन्ते तथा च उक्तं न्यायसिद्धान्तमुक्तावल्यां शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्याद्व्यवहारतश्च वाक्यस्य शेषाद्विवृतेर्वदन्ति सान्निध्यतसिद्धपदस्य वृद्धाः। पुनरेकवारं न्यायसिद्धान्ते मुक्तावलीस्थं श्लोकं कथयामि। शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्याद्व्यवहारतश्च वाक्यस्य शेषाद्विवृतेर्वदन्ति सान्निध्यतसिद्धपदस्य वृद्धाः इति। लःकर्मणि च भावे चाकर्मकेभ्यः इति व्याकरणस्य अनुशासनं वर्तते। तस्माद् अनुशासनात् स्वरव्ययम् इत्यादि कोशाच्च एवं गामानय अश्वं बधान इत्यादि वृद्धव्यवहाराच्च शक्तिग्रहः भवितुमर्हन्ति। एवं व्याकरणकोश आप्तवाक्येत्यादि रीत्या बहवः शक्तिग्राहकाः तत्र न्यायसिद्धान्तमुक्तावल्यां प्रदर्शिताः। एकैकस्यापि उदाहरणानि प्रदर्शितानि। एवं सति शक्तिग्राहकं किमिति स्पष्टतया प्रतीयमाने सत्यपि किमत्र पाठे पाठ्यते। यतोहि पाठस्य शीर्षकं शक्तिग्राहकनिर्णय इति मया प्रतिज्ञातं। तर्हि शक्तिग्राहकाणां विषये चर्चा तु ग्रन्थान्तरे स्पष्टं कृता वर्तते। तर्हि पुनरत्र नागेशेन शक्तिप्रकरणे किं विचार्यते
तस्मात् ಈ ಶಕ್ತಿಗ್ರಾಹಕಂ ಕಿಮಿತಿ ಸ್ಪಷ್ಟತೆಯ ಪ್ರತೀಯಮಾನೆ ಸತಿ ಕಿಮತ್ರ ಪಾಠ್ಯತೆ ಇತಿ ಸಂಶಯಸ್ತು ಭವತಾಂ ಉದೇತ್ಯೇವ ಕಿಂತು ತತ್ರ ಶಕ್ತಿಗ್ರಾಹಕತ್ವೇನ ಪಠಿತೇಷು ಅಪರಿಗಣಿತಂ ತಾದಾತ್ಮ್ಯಮಿತಿ ಕಿಂಚಿದ್ ವಿಲಕ್ಷಣಮಪಿ ಶಕ್ತಿಗ್ರಾಹಕಂ ಇತಿ ನಾಗೇಶೇನ ಸ್ವೀಕೃತಮಸ್ತಿ ತದತ್ರ ವಿಸ್ತರೇಣ ನಿರೂಪ್ಯತೆ ಪ್ರಸಂಗವಶಾತ್ ಡಿತ್ಥತ್ವಾದಿ ತ್ವಪ್ರಪ್ತಿಯಾಂತ ವೃತ್ತಿ ಕಥಂ ಸಂಭವತೀತ್ಯಪಿ ನಿರೂಪ್ಯತೆ ಘಟತ್ವ ಪಟತ್ವ ಇತ್ಯಾದಿವತ್ ಡಿತ್ಥತ್ವ ಇತಿ ತ್ವಪ್ರಪ್ತಿಯಾಂತ ವೃತ್ತಿ ಕಥಂ ಸಂಭವತೀತ್ಯಪಿ ಪ್ರಸಂಗವಶಾದತ್ರ ನಿರೂಪ್ಯತೆ ಏವಮೇವ ಪ್ರಾಥಮಿಕ ಕಲ್ಪೆ ಡಿತ್ಥತ್ವಮಿತಿ ಶಬ್ದಃ ಅರ್ಥಾತ್ ಪ್ರಾಥಮಿಕ ಕಲ್ಪೆ ಡಿತ್ಥತ್ವಮಿತಿ ಶಬ್ದೋ ನಾಮ ಪ್ರಥಮಕಲ್ಪಸ್ಥಃ ಯಃ ಕಶ್ಚನ ಡಿತ್ಥಃ ತದ್ವಾಚಕಾತ್ ಡಿತ್ಥ ಇತಿ ಶಬ್ದಾತ್ ಕೃತಃ ತ್ವಪ್ರಪ್ತಯಃ ತಾದೃಶ ತ್ವಪ್ರಪ್ತಿಯಾಂತ ವೃತ್ತಿಃ ಡಿತ್ಥತ್ವಮಿತ್ಯಪಿ ಶಬ್ದಃ ಕಥಮುತ್ಪದ್ಯತೆ ಇತ್ಯಪಿ ಅಸ್ಮಿನ್ ಪಾಠೆ ಇದಾನಿಂ ನಿರೂಪ್ಯತೆ. ಏವಂಚ ಪಾಠೇಸ್ಮಿನ್ ಛಾತ್ರಾಃ ಏತಾನ್ ಸರ್ವಾನ್ ಅಂಶಾನ್ ಅವಗಚ್ಛಂತಿ ತೇಷಾಂ ಅಂಶಾನಾಂ ಬೋಧನಮೇವ ಪಾಠಸ್ಯಾಸ್ಯ ಮುಖ್ಯಂ ಉದ್ದೇಶ್ಯಂ. ಯಥಾ ಅಸ್ಮಾಭಿಃ ಇದಾನಿಂ ಪ್ರತಿಜ್ಞಾತಂ ಏತಾವತ್ಪರ್ಯಂತಂ ಪ್ರತಿಜ್ಞಾತಂ ಶಕ್ತಿಗ್ರಾಹಕೇಷು ಬಹುಷು ಸತ್ಸ್ವಪಿ ತೇಷು ತಾದಾತ್ಮ್ಯಮಿತಿ ಕಿಂಚಿತ್ ಅಪರಿಗಣಿತಂ ತಾದಾತ್ಮ್ಯಸ್ಯಾಪಿ ಶಕ್ತಿಗ್ರಾಹಕತ್ವಂ ಅಸ್ತಿ ತದ್ ಅತ್ರ ನಾಗೇಶೇನ ಸೂಚ್ಯತೆ ಇತಿ. ಅತಃ ಇತಃ ಪರಂ ತಾದಾತ್ಮ್ಯಸ್ಯ ಶಕ್ತಿಗ್ರಾಹಕತ್ವಂ ಕಥಂ ಭವತಿ ಇತ್ಯಮುಂ ಅಂಶಂ ಪಶ್ಯಾಮಃ. ಈಶ್ವರೇಚ್ಛಾದಿಭಿನ್ನಂ ವಾಚ್ಯವಾಚಕಭಾವಾಪರಪರ್ಯಾಯಂ ಪದಪದಾರ್ಥಯೋರ್मध्ये ವಿದ್ಯಮಾನಂ ಸಂಬಂಧವಿಶೇಷಂ ಶಕ್ತಿಂ ಮನುತೆ ನಾಗೇಶಃ. ತಸ್ಯಾಶ್ಚ ಗ್ರಾಹಕಂ ಅರ್ಥಾತ್ ಜ್ಞಾಪಕಂ ಕಿಮಿತಿ ಚೇತ್ ತಾದಾತ್ಮ್ಯಮೇವ ಶಕ್ತಿಗ್ರಾಹಕಂ ಇತಿ ನಾಗೇಶಸ್ಯ ಸಿದ್ಧಾಂತಃ ವರ್ತತೆ. ಕಿಂ ನಾಮ ತಾದಾತ್ಮ್ಯಂ ಯತ್ ಅತ್ರ ನಾಗೇಶೇನ ಶಕ್ತಿಗ್ರಾಹಕತ್ವೇನ ಪ್ರಸ್ತೂಯತೆ ಕಿಂ ತತ್ ತಾದಾತ್ಮ್ಯಂ ಇತಿ ಪ್ರಶ್ನೆ ಯದ್ಯಪಿ ಅಗ್ರಿಮೇಷು ಪಾಠೇಷು ತಾದಾತ್ಮ್ಯಮಧಿಕೃತ್ಯ ವಿಸ್ತರೇಣ ಚರ್ಚಾ ಭವಿಷ್ಯತಿ ತಸ್ಮಾತ್ ಕೇವಲಂ ಪ್ರಕೃತಿ ಏತಾವತ್ ಕಥಯಾಮಿ ಭೇದ ವಿಶಿಷ್ಟಾರೋಪಿತಾ ಭೇದ ಏವ ತಾದಾತ್ಮ್ಯಮಿತಿ. ಭೇದ ವಿಶಿಷ್ಟಃ ಅಭೇದಃ ಭೇದ ವಿಶಿಷ್ಟಃ ಅಭೇದಃ ಇತ್ಯುಕ್ತೆ ಆರೋಪಿತಾ ಭೇದಃ ಭೇದ ವಿಶಿಷ್ಟ ಆರೋಪಿತಾ ಭೇದ ಏವ ತಾದಾತ್ಮ್ಯಮಿತಿ. ಉದಾಹರಣಂ ಪಶ್ಯಾಮಃ. ಅಯಂ ಘಟಃ ಇತಿ ಇದಂ ಪದಾರ್ಥಸ್ಯ ಘಟಶಬ್ದಸ್ಯ ಚ ಮಧ್ಯೆ ತಾದಾತ್ಮ್ಯಂ ಯತ್ ಪ್ರತೀಯತೆ ತದೇವ ತಾದಾತ್ಮ್ಯಂ ಘಟಶಬ್ದಸ್ಯ ಕಂಬುಗ್ರೀವಾದಿಮತಿ ಶಕ್ತಿಂ ಗ್ರಾಹಯತಿ ಇತಿ ನಾಗೇಶಸ್ಯ ಅಭಿಪ್ರಾಯಃ ವರ್ತತೆ. ಪಶ್ಯಂತು ಪುರತಃ ವಿದ್ಯಮಾನಂ ಇದಂ ಪದಾರ್ಥಂ ಪ್ರದರ್ಶ್ಯ ಘಟಃ ಇತಿ ಶಬ್ದಃ ಉಚ್ಚಾರ್ಯತೆ. ತಸ್ಮಾತ್ ಇದಂ ಪದಾರ್ಥಸ್ಯ ಘಟಶಬ್ದಸ್ಯ ಚ ಕಿಂಚಿತ್ ತಾದಾತ್ಮ್ಯಂ ಪ್ರತೀಯತೆ ಅಯಂ ಘಟ ಇತಿ ವ್ಯವಹಾರೇಣ. ಅಯಂ ಘಟ ಇತಿ ತಾದಾತ್ಮ್ಯಮೇವ ಘಟಶಬ್ದಸ್ಯ ಕಂಬುಗ್ರೀವಾದಿಮತಿ ಶಕ್ತಿಂ ಗ್ರಾಹಯತಿ ಇತಿ ನಾಗೇಶಸ್ಯ ಆಶಯಃ. ಏತಚ್ಚ ತಾದಾತ್ಮ್ಯಂ ಅಯಂ ಘಟಃ ಇತಿ ತಾದಾತ್ಮ್ಯಂ ಕಿಂ ಮೂಲಕಂ ಕಥಂ ಶಬ್ದಾರ್ಥಯೋಃ ಅರ್ಥಾತ್ ಇದಂ ಪದಾರ್ಥಸ್ಯ ಘಟಶಬ್ದಸ್ಯ ಚ ಮಧ್ಯೆ ಇದಂ ತಾದಾತ್ಮ್ಯಂ ಅಸ್ತಿ ಇತಿ ಅಸ್ಮಾಭಿಃ ಜ್ಞಾತುಂ ಶಕ್ಯತೆ ಇತಿ ಚೇತ್ ಏತಚ್ಚ ತಾದಾತ್ಮ್ಯಂ ಅಧ್ಯಾಸಮೂಲಕಂ ಇತಿ ನಾಗೇಶಸ್ಯ ಆಶಯಃ. ಅಧ್ಯಾಸಮೂಲಕಂ ಇತಿ ಕಥನೇನ ಶಬ್ದಾರ್ಥಯೋರ್मध्ये ಕಶ್ಚನ ಅಭ್ಯಾಸಃ ವರ್ತತೆ. ತಂ ಅಧ್ಯಾಸಂ ಮೂಲೀಕೃತ್ಯ ಆಧಾರೀಕೃತ್ಯ ಇದಂ ತಾದಾತ್ಮ್ಯಂ ಪ್ರತೀಯತೆ ಇತ್ಯರ್ಥಃ ವರ್ಣನೀಯಃ. किन्तु प्रथमतः अभ्यासो नाम कः इति ज्ञाते एव खलु अध्यासमूलकं तादात्म्यम् इति ज्ञातुं शक्यते. तस्मात् अध्यासो नाम कः इति पश्यामः. अन्यस्मिन् अन्यधर्मावभासोऽध्यासः. यथा शुक्तौ रजतधर्मस्य रजतत्वाभासः,
शुक्तौ वस्तुतः रजतत्वं नास्ति, किन्तु रजतत्वं तत्र भासते। इदमेव रजतत्वस्य अध्यासः इत्युच्यते। एतदध्यासमूलकतैव अस्माभिः इदं रजतम् इति तादात्म्यञ्च अनुभूयते। इदं रजतमिति इदं पदार्थ रजतपदार्थयोस्तादात्म्यञ्च प्रतीयते अस्मादध्यासात्। तथा प्रकृतेऽपि अयं घट इति इदं पदार्थे घटशब्दस्य तादात्म्यं प्रतीयते, तच्च इदं पदार्थे घटशब्दस्य अध्यासादेव सम्भवति। एवञ्च अयं घट इति तादात्म्यमेव घटपदस्य कम्बुग्रीवादिमतिशक्तिं ग्राहयति। इदानीम् एतावता अस्माभिः किं प्रतिपादितम् इत्युक्ते तादात्म्यं शक्तिग्राहकम् इति प्रतिपादितम्। न तु तादात्म्यमेव पदपदार्थयोर्मध्ये विद्यमानः सम्बन्धः। श्रूयतां, नागेशस्याशयः इत्थं वर्तते। पदपदार्थयोः मध्ये विद्यमानः कश्चन सम्बन्धविशेषः वाच्यवाचकभावापरपर्यायः शक्तिरिति परिगण्यमानः सः विलक्षणः कश्चन वर्तते। सा च शक्तिः अर्थात् सम्बन्धविशेषः पदपदार्थयोर्मध्ये विद्यमानेन तादात्म्येन ज्ञाप्यते तावदेव, न तु तादात्म्यमेव शक्तिरिति वा शक्तिरेव तादात्म्यं वा इत्यनयोः अभेदो नास्ति। तादात्म्यमन्यत्, तेन तादात्म्येन ज्ञाप्यमाना शक्तिरन्या। सम्बन्धस्तु शक्तिरेव। वाच्यवाचकभावापरपर्यायः सम्बन्धः शक्तिः। तर्हि एवं शङ्का स्यात्, यदि तयोर्मध्ये भासमानस्य अयं घट इति तादात्म्यस्यैव शक्तित्वस्वीकारे का क्षतिः? तादात्म्यज्ञाप्या शक्तिः इति कथनापेक्षया तादात्म्यमेव शक्तिरित्युक्तौ का क्षतिः इति कश्चन प्रासङ्गिकविचारः। इति चेत् अत्रोच्यते शक्तिर्नाम पदपदार्थयोः मध्ये सम्बन्धः इति विगते पाठे एव छात्रैः सम्यक् अवबुद्धम्। शक्तिस्वरूपनिर्णयाख्ये पाठे एव विस्तरेण एतत् प्रपञ्चितमस्ति यत् शक्तिर्नाम पदपदार्थयोर्मध्ये विद्यमानः सम्बन्धविशेषः इति। एवं सति तादात्म्यमेव शक्तिर्भवतु इति प्रश्नस्य पर्यवसानं कुत्र भवति इत्युक्ते तादात्म्यमेव तयोर्मध्ये सम्बन्धो भवतु इत्यत्र पर्यवसानं स्यात्। तथा सति तादात्म्यस्य सम्बन्धत्वायोगात् सम्बन्धरूपशक्तित्वमपि तस्य न घटते। कुतः तस्य सम्बन्धत्वायोगः इति चेत् इदानीं समनन्तरमेव मया उक्तं तादात्म्यं नाम किम् इत्युक्ते भेदविशिष्टारोपिताभेदः इति। एवं सति तादात्म्ये घटकतया द्वौ अंशौ स्तः, भेदः कश्चन अभेदः कश्चन। कुत्रापि भेदः इति कश्चन सम्बन्धः इति कुत्रापि प्रसिद्धो वा नापि लोके प्रसिद्धः नापि तन्त्रान्तरेपि प्रसिद्धः। एवञ्च तादात्म्यघटकस्य भेदस्य कुत्रापि सम्बन्धत्वं न प्रसिद्धमिति तद्घटिततादात्म्यमपि न सम्बन्धः। तस्मात् तादात्म्यं सम्बन्धज्ञापकमेव भवति, न तु स्वयमेव पदपदार्थयोर्मध्ये विद्यमानः सम्बन्धो भवति। अयि भो, तादात्म्ये द्वौ अंशौ घटकौ भेदः अभेदश्च, तत्र भेदस्य सम्बन्धत्वं कुत्रापि नास्ति, कुत्रापि प्रसिद्धिर्नास्ति इति तु जानीमः। किन्तु नीलो घटः इत्यादिस्थलेषु, नीलमुत्पलम् इत्यादिस्थलेषु च अभेदसम्बन्धेनान्वयः इति व्यवहारदर्शनात् तादात्म्यघटकस्य अभेदस्य सम्बन्धत्वसत्वात् तद्घटितं तादात्म्यं पदपदार्थयोः सम्बन्धरूपा शक्तिर्भवतु इति चेत् अभेदस्यापि सम्बन्धत्वं नैव युज्यते। भेदस्य यथा सम्बन्धत्वं नैव युज्यते, अभेदस्यापि सम्बन्धत्वं नैव युज्यते।
ಕೇವಲಂ ಭ್ರಾಂತ್ಯಾ ನೀಲೋಘಟ ಇತ್ಯಾದಿಷು ಅಭೇದೇನ ಅನ್ವಯಃ ಇತಿ ವ್ಯವಹಾರಃ. ತತ್ತು ವ್ಯವಹಾರಮಾತ್ರಂ ನಸ್ತು ವಸ್ತುಸ್ಥಿತಿಃ. ಕುತಃ ಅಭೇದಸ್ಯ ಕುತಃ ಸಂಬಂಧತ್ವಂ ನ ಯುಜ್ಯತೆ, ಕುತಃ ಪ್ರಸಿದ್ಧಃ ವ್ಯವಹಾರಃ ಬಾಧ್ಯತೆ ಇತಿ ಚೇತ್ ಶ್ರೂಯತಾಂ ಸಂಬಂಧೋ ನಾಮ ಸಂಬಂಧಿಭ್ಯಾಂ ಭಿನ್ನಃ ದ್ವಿಷ್ಠಃ ಇತಿ ಸಾರ್ವಜನೀನೋಯಂ ವಿಷಯಃ. ಅಭೇದಸ್ಯ ನಾಪಿ ನೀಲಘಟರೂಪ ಸಂಬಂಧಿಭ್ಯಾಂ ಭೇದೋಸ್ತಿ ನಾಪಿ ನೀಲಘಟ ವಸ್ತುದ್ವಯ ಸ್ಥಿತಿಶ್ಚ ವರ್ತತೆ, ಅತಃ ದ್ವಿಷ್ಠತ್ವಂ ನ ವರ್ತತೆ. ನೀಲಘಟಯೋರ್मध्ये ಅಭೇದಃ ಇತಿ ವಕ್ತವ್ಯಂ, ತತ್ರ ನೀಲಘಟೌ ಚ ಏಕ ಏವೇತಿ ಕೃತ್ವಾ ವಸ್ತುದ್ವಯಸ್ಯ ಅಭಾವಾತ್ ದ್ವಿಷ್ಠತ್ವಂ ನೈವ ಘಟತೆ. ಅತಃ ಸಂಬಂಧ ಸಾಮಾನ್ಯ ಲಕ್ಷಣ ಅನಾಕ್ರಾಂತತ್ವಾದೇವ ತಸ್ಯ ಸಂಬಂಧತ್ವಂ ನೈವ ಘಟತೆ. ಅಪಿ ಚ ಅಭೇದಸ್ಯ ಸಂಬಂಧತ್ವೇ ರಾಹೋಶಿರ ಇತ್ಯತ್ರ ಅಭೇದ ಸಂಬಂಧವಾಚಕತೆಯೈವ ಷಷ್ಠ್ಯಾ ಉಪಪತ್ತೌ ಷಷ್ಠೀ ಸಮರ್ಥನಾಯ ವ್ಯಪದೇಶಿವದ್ಭಾವಾಶ್ರಯಣಸ್ಯ ಅಪೇಕ್ಷಾ ನಾಸ್ತಿ. ಕಿಂತು ಭಾಷ್ಯಕೃತಾ ತಾವದ್ ವ್ಯಪದೇಶಿವದ್ಭಾವೇನ ಷಷ್ಠೀ ಸಮರ್ಥಿತಾ ವರ್ತತೆ. ಅವಗತಂ ಖಲು ಸಂಬಂಧಾರ್ಥೇ ಷಷ್ಠೀ ವಿಹಿತಾ. ರಾಹೋಶಿರ ಇತ್ಯತ್ರ ರಾಹುಪದಾರ್ಥಸ್ಯ ಶಿರಃ ಪದಾರ್ಥಸ್ಯ ಚ ಏಕತ್ವಾತ್ ತತ್ರ ಸಂಬಂಧ ಏವ ನಾಸ್ತಿ. ತರ್हि ಸಂಬಂಧಬೋಧಿಕಾ ಷಷ್ಠೀ ಕಥಂ ಇತಿ ಪ್ರಶ್ನೆ ವ್ಯಪದೇಶಿವದ್ಭಾವೇನ ಸಾ ಷಷ್ಠೀ ಉಪಪಾದನೀಯ ಇತಿ ಭಾಷ್ಯಕೃತಾ ಸಮಾಹಿತಮಸ್ತಿ. ಕುತಃ ತಾವತ್ಪರ್ಯಂತಮನುಧಾವನಂ ಕರ್ತವ್ಯಂ? ಯತೋ ಹಿ ರಾಹೋಶಿರ ಇತ್ಯತ್ರ ಪದಾರ್ಥಸ್ಯ ಏಕತ್ವೇಪಿ ಅಭೇದರೂಪ ಸಂಬಂಧಸ್ಯ ಸತ್ವಾತ್ ಅಭೇದರೂಪ ಸಂಬಂಧ ಬೋಧಕತೆಯೇವ ಷಷ್ಠೀ ಆಗತಾ ಇತಿ ವಕ್ತುಂ ಶಕ್ಯಮಾಸೀತ್. ತಥಾಪಿ ಭಾಷ್ಯಕೃತಾ ಏತಾದೃಶಂ ಸಮಾಧಾನಂ ಪರಿತ್ಯಜ್ಯ ವ್ಯಪದೇಶಿವದ್ಭಾವೇನ ಷಷ್ಠೀ ಇತಿ ಪರ್ಯಂತಂ ಅನುಧಾವನಂ ಕೃತಂ. ಅಪಿ ಚ ರಾಜ್ಞಃ ಪುರುಷ ಇತ್ಯಾದಿಷು ಯಥಾ ದ್ವಯೋಃ ಪದಾರ್ಥಯೋಃ ಸಂಬಂಧ ಸದ್ವಾತ್ ತದ್ವಾಚಕತೆಯಾ ಷಷ್ಠೀ ಪ್ರವೃತ್ತಾ ತಥಾ ನೀಲೋಘಟ ಇತ್ಯತ್ರಾಪಿ ಅಭೇದರೂಪ ಸಂಬಂಧಸ್ಯ ಸತ್ವಾತ್ ತದ್ವಾಚಕತೆಯಾ ಷಷ್ಠೀ ಪ್ರಸಜ್ಯೇತ. ತಸ್ಮಾತ್ ಅಭೇದೋ ನ ಸಂಬಂಧ ಇತಿ ನಾಗೇಶ ಸಿದ್ಧಾಂತಃ. ಏವಂಚ ತಾದಾತ್ಮ್ಯ ಘಟಕಸ್ಯ ಅಭೇದಸ್ಯಾಪಿ ಉಪರ್ಯುಕ್ತ ದೂಷಣೈಃ ಸಂಬಂಧತ್ವಂ ನೈವ ಯುಜ್ಯತೆ. ಅಭೇದಸ್ಯಾಪಿ ಸಂಬಂಧತ್ವಾಭಾವಾತ್ ತಾದಾತ್ಮ್ಯ ಘಟಿತಸ್ಯ ತಾದಾತ್ಮ್ಯ ಘಟಕಸ್ಯ ಭೇದಸ್ಯಾಪಿ ಸಂಬಂಧತ್ವಂ ನಾಸ್ತಿ ಅಭೇದಸ್ಯಾಪಿ ಸಂಬಂಧತ್ವಂ ನಾಸ್ತಿ. ತರ್हि ತಾದಾತ್ಮ್ಯ ಘಟಕಯೋಃ ಉಭಯೋರಪಿ ಸಂಬಂಧತ್ವಾಭಾವೇ ತದ್ಘಟಿತಸ್ಯ ತಾದಾತ್ಮ್ಯಸ್ಯ ಸಂಬಂಧತ್ವಂ ಕಥಂ ವಾ ಯುಜ್ಯೇತ? ತಸ್ಮಾತ್ ತಾದಾತ್ಮ್ಯಂ ನೈವ ಸಂಬಂಧಃ ಅಪಿತು ತಾದಾತ್ಮ್ಯಂ ಸಂಬಂಧ ಜ್ಞಾಪಕಃ. ಏವಂ ಪ್ರಕಾರೇಣ ನಾಗೇಶೇನ ತಾದಾತ್ಮ್ಯಸ್ಯ ಶಕ್ತಿಗ್ರಾಹಕತ್ವಂ ವ್ಯವಸ್ಥಾಪಿತಂ ನ ತು ತಾದಾತ್ಮ್ಯಮೇವ ಶಕ್ತಿಃ ಇತಿ. ಛಾತ್ರಾಃ ಸರ್ವದಾ ನಾಗೇಶಃ ಕಿಂ ಕರೋತಿ? ಸ್ವೋಕ್ತಾರ್ಥಂ ಸ್ವಕಪೋಲಕಲ್ಪಿತಂ ಇತಿ ಕಥಯಿತುಂ ನ ಪ್ರಯತತೆ. ಸ್ವೋಕ್ತಾರ್ಥಂ ಸರ್ವಥಾ ಋಷಿವಚನಾದಿಭಿಃ ದೃಢಯತಿ. ತದ್ವತ್ ತಾದಾತ್ಮ್ಯಂ ಶಕ್ತಿಗ್ರಾಹಕಂ ಇತ್ಯಸ್ಮಿನ್ ವಿಷಯೇ ಭಾಷ್ಯ ಸಂವಾದಮಪಿ ಪ್ರದರ್ಶಯತಿ ನಾಗೇಶಃ. ಏತಾವತ್ಪರ್ಯಂತಂ ಯದುಕ್ತಂ ಶಕ್ತಿಗ್ರಾಹಕಂ ತಾದಾತ್ಮ್ಯಂ ತಚ್ಚ ತಾದಾತ್ಮ್ಯಂ ಅಧ್ಯಾಸಮೂಲಕಂ ಇತಿ ತತ್ರಾರ್ಥೇ ಭಾಷ್ಯ ಸಂವಾದೋಪಿ ವರ್ತತೆ ಇತಿ ನಾಗೇಶಃ ಪ್ರದರ್ಶಯತಿ. ಕಿಂ ತತ್ ಸಂವಾದಿ ಭಾಷ್ಯಂ ಇತಿ ಚೇತ್ ತಚ್ಚ ಭಾಷ್ಯಂ ಇತ್ತಮಸ್ತಿ. ಸಂಕೇತಸ್ತು ಪದಪದಾರ್ಥಯೋಃ ಇತರೇತರಾಭ್ಯಾಸರೂಪಃ ಸ್ಮೃತ್ಯಾತ್ಮಕಃ ಯೋಯಂ ಶಬ್ದಃ ಸೋರ್ಥಃ ಯೋರ್ಥಃ ಸಶಬ್ದ ಇತಿ. ಪುನರೇಕವಾರಂ ಅನುವದಾಮಿ ಭಾಷ್ಯಪಂಕ್ತಿಂ. ಸಂಕೇತಸ್ತು ಪದಪದಾರ್ಥಯೋಃ ಇತರೇತರಾಭ್ಯಾಸರೂಪಃ ಸ್ಮೃತ್ಯಾತ್ಮಕಃ ಯೋಯಂ ಶಬ್ದಃ ಸೋರ್ಥಃ ಯೋರ್ಥಃ ಸಶಬ್ದ ಇತಿ. ಅನೇನ ಚ ಭಾಷ್ಯೇನ
स्पष्टं ज्ञायते यत् संकेत एव तादात्म्यं तच्च अध्यासमूलकम् इति। अत्र च भाष्ये संकेतस्य अर्थात् तादात्म्यस्य अध्यासरूपत्वं खलु उक्तं। स्मरन्तु पंक्तिं, संकेतस्तु पदपदार्थयोरितरेतर अभ्यासरूपः इति। संकेतस्य अभ्यासरूपत्वं खलु उक्तं, तत्कथं नागेशेन तावत् अस्य अभ्यासमूलकत्वे इदं भाष्यं संवादि भवति इत्युक्तं। तस्मात् इदं भाष्यं अभ्यासात्मकत्वे संवादि स्यात्, न तु अध्यासमूलकत्वे संवादि स्यात्। अतः कथम् अस्य तस्य अध्यासमूलकत्वे इदं भाष्यं संवादि भवति इति प्रश्नः स्यात्। अत्रोच्यते संकेतस्तु पदपदार्थयोः इतरेतर अभ्यासरूपः इति भाष्ये रूपशब्दः न प्रसिद्धार्थकः, येन अध्यासात्मकः संकेतः इत्यर्थः स्यात्, अपि तु कारणघयन्तः। रूप्यते, बोध्यते, ज्ञाप्यते अनेनेति रूपशब्दः बोधकपरः। रूप्यते, बोध्यते, ज्ञाप्यते अनेन इति व्युत्पत्त्या रूपशब्दः बोधकपरः। एवं सति अध्यासरूप इत्यस्य विग्रहवाक्यं कथं वक्तव्यम्? अध्यासः रूपः अर्थात् बोधकः यस्य संकेतस्य इति बहुव्रीहिणा संकेतस्य अभ्यास एव ज्ञापकः इत्यर्थो लभ्यते। एवञ्च अनेन भाष्येण स्पष्टं ज्ञायते यत् अभ्यासज्ञाप्यः संकेत इति। अथवा रूपशब्दः कारणघयन्तः इति स्वीकृत्य एतावत्पर्यन्तं समाधानमुक्तं, किन्तु रूपशब्दः कर्मघयन्तः इति स्वीकृत्याप्यर्थोऽयं साधयितुं शक्यः। तथा हि रूप्यते असौ इति रूपः ज्ञाप्य इत्यर्थः, अभ्यासेन रूपः ज्ञाप्यः अध्यासरूपः इति तृतीया तत्पुरुषसमासः। एवञ्च संकेतः अभ्यासरूपः इत्युक्ते अध्यासज्ञाप्य इत्यर्थस्य क्लिष्टकल्पनां विनापि साध्यत्वात् बहुव्रीह्याश्रयणं व्यर्थम्। अपि च करणे घञ् प्रत्ययस्य विधानाभावात् अकदिकगप्त्या करणे घञः आश्रयणं कर्तव्यं। प्रकृते तु गप्त्यन्तरे सति रूपशब्दस्य कर्मघयन्तत्वं स्वीकृत्यापि अभिप्रेतार्थसिद्धौ गप्त्यन्तरे सति तथा कल्पनमनुचितमेव स्यात्। अपि च अस्तु यथा कथञ्चित् करणे घयं स्वीकुर्मः, किन्तु करणे घयस्वीकारेपि करणघयन्तपक्षे अध्यासः रूपः बोधकः यस्य इति बहुव्रीहिसमासः कल्पनीयः। बहुव्रीहिपक्षे अन्यपदार्थकल्पनाप्रयुक्तं गौरवं तु वर्तते एव। एवञ्च संकेतस्य इत्यारभ्य अभ्यासरूप इति पर्यन्तं विद्यमानेन भाष्येन तादात्म्यस्य अभ्यासमूलकत्वम् उक्तं भवति। योऽयं शब्द इत्यारभ्य विद्यमानेन भाष्येन तु पदपदार्थयोः तादात्म्यसत्त्वे प्रमाणं प्रतिपाद्यते। योऽयं शब्दः सः अर्थः, योऽयम् अर्थः सः शब्दः इति भाष्येन शब्दार्थयोस्तादात्म्यमप्यस्ति इति प्रतिपाद्यते। न केवलं प्रकृतभाष्यं तत्र प्रमाणं नाम शब्दार्थयोः तादात्म्यसत्त्वे न केवलम् एतद्भाष्यं प्रमाणम्, अपि तु अन्यान्यपि एतद्विषये प्रमाणानि उपलभ्यन्ते। तथा हि ओमित्येकाक्षरं ब्रह्म, एकाक्षरस्य शब्दस्य ब्रह्मणा सह अभेदः प्रतिपाद्यते श्रुत्या ओमित्येकाक्षरं ब्रह्म इति। एवञ्च तया श्रुत्या एकाक्षरस्य ब्रह्मणस्य च तादात्म्यं प्रतीयते। ऋषिणापि व्याकरणे शास्त्रे वृद्धिरादैच् इति प्रतिपाद्यस्य प्रतिपादकशब्दस्य च तादात्म्यं बोध्यते। आदैचाम् अर्थानां वृद्धिरिति शब्दस्य च तत्र तादात्म्यं बोध्यते इत्यर्थः।
ಕಂಬುಗ್ರೀವಾದಿಮಾನ್ ಘಟ ಇತಿ ಲೋಕವ್ಯವಹಾರೇಣಾಪಿ ಘಟಶಬ್ದಸ್ಯ ಕಂಬುಗ್ರೀವಾದಿಮತಶ್ಚ ಅಭೇದಃ ಪ್ರತೀಯತೆ ಏವಂಚ ಶ್ರುತಿಸ್ಮೃತಿ ಲೋಕವ್ಯವಹಾರ ಅಪಿ ಏತದ್ವಿಷಯೇ ಪ್ರಮಾಣಾನಿ ವರ್ತಂತೆ ಇತಿ ತಾದಾತ್ಮ್ಯವಿಷಯೇ ಭಾಷ್ಯ ಸಂವಾದಃ ಏತಾವತಾ ಭವತಾ ಶ್ರುತಃ. ಇದಾನೀಂ ಕಶ್ಚನ ಆಕ್ಷೇಪಃ ಸ್ಯಾತ್ ವೃದ್ಧಿರಾದೈಚ್ ಓಮಿತ್ಯೇಕಾಕ್ಷರಂ ಬ್ರಹ್ಮ ಇತಿ ತಾದಾತ್ಮ್ಯಂ ಅಸ್ತು ನಾಮ किन्तु लोके कश्चन आधुनिकोऽपि पुरुषः अयं घटः अयं गोविन्दः इत्येवं रीत्या व्यवहारं करोति. तत्त च गोविन्द इदं पदार्थयोः घट इदं पदार्थयोः तादात्म्यं प्रतीयते. किं तदपि तादात्म्यं तत्तच्छब्दानां शक्तिं ग्राहयति वा इति कश्चन आक्षेपः अवश्यम् उदेति चेत् तद्विषये नागेशः किं कथयति इति इदानीं पश्यामः. संकेतस्तु पदपदार्थयोः इतरेतराभ्यासरूपः स्मृत्यात्मकः योऽयं शब्दः सोऽर्थः योऽर्थस्तशब्द इत्यनेन भाष्येन संकेत एव तादात्म्यं तच्च अध्यासमूलकम् इति स्पष्टं लभ्यते इति एतावता प्रतिपादितम्. इदानीं तेन च भाष्येण अन्योप्यंशो लभ्यते इति जानीमः. तद्धि पाणिन्यादि ऋषिपरिभाषितस्यैव तादात्म्यस्य शक्तिग्राहकत्वम् अन्येषां तादात्म्यानां तु लक्षणाग्राहकत्वमेव न तु शक्तिग्राहकत्वमिति. तथा हि उपरि प्रदर्शिते भाष्ये संकेतः पदपदार्थयोरितरेध्यासरूपः स्मृत्यात्मकः इति कश्चन शब्दः तत्र प्रयुक्तः वर्तते. तस्य च अयमर्थः यत् स्मृतिः पाणिन्यादिशास्त्रं तत्र आत्मा यस्येति व्युत्पत्त्या स्मृतिबोधित इत्यर्थः लभ्यते. तेन च ऋषिपरिभाषितानामेव संकेतत्वं तेषामेव च शक्तिग्राहकत्वं न तु आधुनिकसंकेतस्य अनियतत्वादिति सूचितं भवति. आधुनिकसंकेतः द्विधा वर्तते, शास्त्रबोधितः शास्त्र अबोधितश्च. द्वादशेहिनि पिता नाम कुर्यादिति शास्त्रेण बोधितः संकेतः नामपदेन व्यवह्रियते. यथा गोविन्द इति कस्यचित् पुरुषस्य द्वादशेह्नि क्रियमाणं नाम. शास्त्राबोधितः संकेतः संज्ञेति व्यवह्रियते. यथा घट इति कस्यचित् संज्ञा. ऋषिपरिभाषितानामेव शक्तिग्राहकत्वम् इत्युक्तत्वात् तयोरुभयोरपि संकेतयोः लक्षणाग्राहकत्वमेव न तु शक्तिग्राहकत्वम् इति सिद्ध्यति. तथा च घटगोविन्दादिपदानां मुख्यघटगोविन्दादिगतगुणक्रियादीन् आरोप्य तन्मूलकतयैव घटत्वगोविन्दत्वादिप्रवृत्तिनिमित्तारोपेण बोधः. एवञ्च शक्यतावच्छेदकारोपसत्वा तत्र लक्षणैव न तु शक्तिः. अतः घटोऽयं गोविन्दोऽयम् इत्यादि आधुनिकः संकेतः अर्थात् आधुनिकं तादात्म्यं लक्षणाग्राहकमेव न तु शक्तिग्राहकम् इति सिद्धान्तः. उपर्युक्ते स्थलद्वये लक्षणायाः सत्वे भाष्यं प्रमाणं वर्तते. तथा हि भावप्रत्ययः प्रकृतिजन्यबोधे प्रकारीभूतं धर्मं ब्रूते इति सिद्धान्तः. अतः घटशब्दोत्तरं विहितः भावार्थकत्वप्रत्ययः घटे विद्यमानं घटत्वाख्यं धर्मं ब्रूते. तद्वत् डित्थशब्दाद्विहितस्त्वप्रत्ययः डित्थगतं धर्मं ब्रूते इति वक्तव्यं. किन्तु तत्र प्रकृत्यर्थं विना अन्यो धर्मो न प्रकारतया भासते. यतोहि यदृच्छाशब्दस्थले च पुरुषेच्छाया एव निमित्ततया प्रकारीभूतस्य अर्थगतस्य धर्मस्य कस्यचिदभावात्. अतः प्रकृतिजन्यबोधीय प्रकारीभूत धर्मबोधक भावप्रत्ययः न स्यात्
इत्याक्षिप्य भाष्यकृता इत्थं समाहितं यत् प्रथमकल्पे यो मुख्यो डित्थः तद्गतगुणक्रियासजातीयगुणक्रियाश्रयो यः स उच्यते डित्थ इति। एवञ्च प्राथमकल्पिकडित्थगुणक्रियासदृशगुणक्रिया एव भावप्रत्यर्थः तदभिप्रायेणैव डित्थत्वादिशब्ददर्शनात् इति फलति। तच्च डित्थशब्दस्य तादृशे गुणविशिष्टे लक्षणामन्तरा न संभवति। तच्च एवं रीत्या प्रतिपादनञ्च डित्थशब्दस्य तादृशे गुणविशिष्टे लक्षणामन्तरा न संभवति। वृत्त्युपस्थापितप्रकारीभूतधर्मस्यैव भावप्रत्यार्थत्वात् तत्र अवश्यं लक्षणा स्वीकार्या स्यात्। एवञ्च संज्ञास्थले नामस्थले च लक्षणैवेति स्पष्टमेव ज्ञातम्। अर्थात् आधुनिकसङ्केतस्य लक्षणाग्राहकत्वमेव न तु शक्तिग्राहकत्वमिति भाष्यप्रामाण्याल्लब्धम् इति स्पष्टं ज्ञायते। इदानीं कश्चन प्रश्नः उदेति। इदानीं विद्यमानडित्थशब्दात् त्वप्रत्ययः कथम् इति प्रश्ने प्रथमकल्पे विद्यमानः यो डित्थः तद्गतगुणक्रियादिकमारोप्य तन्मूलकतया तद्गतप्रवृत्तिनिमित्तञ्चारोप्य डित्थशब्दः प्रयुज्यते। तथा च मुख्यडित्थगतगुणक्रियासदृशगुणक्रियादिकम् अत्र प्रवृत्तिनिमित्तं तदेव च भावप्रत्ययार्थः अतः डित्थत्वम् इति त्वप्रत्ययान्तवृत्तिः सङ्गच्छते इति भवता प्रतिपादितं। भवता नाम अस्माभिः इदानीं प्रतिपादितं। किन्तु प्राथमकल्पिकडित्थशब्दात् कथं त्वप्रत्ययः स्यात्? यतोहि ततः पूर्वं डित्थान्तरं तु नास्ति। तर्हि किङ्गतगुणं वा क्रियां वा आरोप्यत्र डित्थत्वमिति त्वप्रत्ययान्तवृत्तिः निरूपयितुं शक्यते। अतः प्राथमकल्पिकडित्थशब्दात् त्वप्रत्ययः कथं युज्यते इति प्रश्नस्तु भवत्येव। तदित्थं भाष्यकृता समाहितं तथा हि यथा तस्य काथञ्चित् कः प्रयोगः तथा वृत्तिरपि डित्थ इति शब्दस्य काथञ्चित् कः प्रयोगः यथा तथा वृत्तिरपि इति भाष्ये उक्तं। कः अस्य भाष्यस्याशयः? एतच्च भाष्यं कैयटेनित्थं व्याख्यातमस्ति। शब्दानां यत्किञ्चित् धर्मावच्छिन्ने एव शक्तिग्रहेण यत्किञ्चित् प्रकारिकैव उपस्थितिरित्युपेयते। अन्यथा शब्दात् निर्विकल्पकज्ञानाभावेन निर्धर्मितावच्छेकशक्तिज्ञानाभावेन च बोध एव न स्यात्। एवञ्च डित्थादिशब्देन यथा शब्दगतानुपूर्व्या एव अर्थे समारोपेण आनुपूर्वीप्रकारकः बोधः तथा तादृश आनुपूर्वीरूपे अर्थे एव त्वादयः स्युः इति एवं रीत्या कैयटेन सः भाष्यग्रन्थः व्याख्यातः वर्तते। तस्य अयम् अभिप्रायः इदानीन्तनडित्थादिशब्देभ्यः कृतस्य भावप्रत्ययस्य प्रथमकल्पस्थडित्तगुणक्रियासदृशगुणक्रियादिकमर्थः प्राथमकल्पिकडित्थशब्दात् कृतस्य भावप्रत्ययस्य तु आनुपूर्वीरूपधर्म एव अर्थ इति फलति। किन्तु इदं व्याख्यानं नातीव समञ्जसं भवति। यतोहि प्राथमकल्पिकडित्थशब्दात् भावप्रत्ययः कथमिति प्रश्ने भाष्यकृता यथा काथञ्चित् कस्तस्य प्रयोगः तथा वृत्तिरपि इत्युक्तं। तत्र काथञ्चित् कः इति पदं श्रूयते। यदि कैयटोक्तरीतिराश्रीयेत तर्हि काथञ्चित् इति प्रयोगे स्वारस्यं न स्यात्। यतोहि घटादिपदादपि शब्दप्रकारकबोधदर्शनेन तस्य सार्वत्रिकत्वात् भाष्यस्थस्य काथञ्चित् इत्यस्य प्रयोगस्य स्वारस्यमेव भज्येत। अतः व्याख्येयं कैयटस्य अयुक्ता इति मन्तव्यम्। एवमेव इदानीन्तनडित्थादिशब्दात् कृतस्य भावप्रत्ययस्य
प्रथमकल्पस्य डित्थादिगत गुणादीनाम् आरोपाद्व्यवहारः इति या व्याख्या वर्तते सापि अयुक्तैव। यतोहि शब्दार्थयोः तादात्म्येन शब्दे आनुपूर्वी प्रकारकत्वे सिद्धे अर्थेपि आनुपूर्वी प्रकारकत्वं सिद्धमिति तादृशप्रकारीभूते अर्थे भावप्रत्ययस्य सुलभतया सिद्धत्वात् आरोपस्य अनुपयोगोऽपि स्यात्। तस्मात् स्थलद्वयेऽपि भावप्रत्ययोपपत्तिः असङ्गता स्यात्। तर्हि कयडोक्तव्याख्यायाम् एवं रीत्या अस्वारस्य दर्शनेन केचन इत्थं व्याख्यान्ति व्यक्तावेव शक्तिः, अतः डित्थादिस्थले प्रकारीभूतस्य धर्मस्य अनङ्गीकारेऽपि न क्षतिः। अतः अन्यत्र विद्यमानानां धर्माणाम् आरोपस्य अपेक्षापि नास्ति। एवं सति डित्थादिशब्दस्य निर्धर्मितावच्छेदकशक्तिग्रहः कल्पनीयो भवति खलु इति चेत् मैवं तत्र व्यक्तिरेव प्रकार इत्यपि स्वीक्रियते। अर्थात् शब्दात् उच्यमान व्यक्तावेव विषयताद्वयं स्वीक्रियते, प्रकारताख्य विषयता विशेष्यताख्य विषयता चेति। एवंच कस्यचित् धर्मस्य आरोपं विनापि प्रकारताख्य विषयताश्रय व्यक्तिबोधकतया भावप्रत्ययोपपत्तिः एतन्मते। तथा च विशेष्यताख्य विषयताश्रय व्यक्तिः प्रकृत्यर्थः, प्रकारताख्य विषयताश्रय व्यक्तिः त्वप्रत्ययार्थः। ईदृशरीतेः अन्यत्र कुत्राप्यदर्शनात् भाष्योक्तस्य कथञ्चिदिति पदस्य स्वारस्यम् अत्र व्याख्याने संगच्छते। अतः तच्च भाष्यम् एवमेव व्याख्येयम् इति नागेशस्य अभिप्रायः। केचन तावत् प्राथमकल्पिकडित्थशब्दात् कथं त्वप्रत्ययः इति प्रश्नं प्रकारान्तरेणापि समादधति। कथं ते समादधति? संसारस्य अनादित्वात् प्रथमकल्पस्यैव भावेन पूर्वपूर्वकल्पस्थडित्तगतगुणादीन् उत्तरोत्तरकल्पस्थडित्थादिषु आरोपेण सर्वत्रैव डित्थशब्दात् आरोपितगुणादिषु त्वप्रत्ययः सम्भवति इति वदन्ति। इदमपि व्याख्यानं पूर्वोक्तहेतुना अयुक्तमेव। अत्रापि पक्षे भाष्योक्तकथञ्चित् पदस्य स्वारस्य अनुपपत्तेः। अतः उपरि प्रदर्शितरीत्यैव प्राथमकल्पिकडित्थादिशब्दात् भावप्रत्ययः उपपादनीयः। तथा सति भाष्योक्तकथञ्चित् पदस्वारस्यमपि संगच्छते। प्रियछात्राः, इदानीम् अद्यतनपाठस्य अन्तिमम् अंशं पश्यामः। एतावता प्रबन्धेन अस्य पाठस्य अयं सारः आसीत्। शक्तिग्राहकं तादात्म्यं, तच्च तादात्म्यम् अभ्यासमूलकं, ऋषिसम्मततादात्म्यमेव शक्तिग्राहकम्, आधुनिकस्थले तावत् तच्च तादात्म्यं लक्षणाग्राहकमेव न तु शक्तिग्राहकम् इति एतावता प्रबन्धेन पाठितम्। अत्र कश्चन अवान्तरः प्रश्नः उदेति। आधुनिकेषु स्थलेषु तादात्म्यं संकेतं वा लक्षणां वा ग्राहयति ततो बोधः इति कथनापेक्षया तत्र साक्षात् तादात्म्यज्ञानादेव बोधः इति कुतो न वक्तुं शक्यते इति प्रश्ने अत्र समादधाति नागेशः। पदात् निर्विकल्पकशक्तिग्रहः शाब्दबोधश्च जायते इति स्वीकारे डित्थादिशब्देषु दोषस्य प्रसंग एव नास्ति। किन्तु शब्दादवश्यं सप्रकारकबोध एव जायते इति स्वीकारात् डित्थादिशब्दात् किं प्रकारको बोधो भवति, किं प्रकारकशक्तिग्रहः कल्पनीयः इत्यादि प्रश्नाः उपजायन्ते। तत्परिहाराय एतावत्पर्यन्तं प्रयासश्च कृतो वर्तते। सर्वोऽयं क्लेशः डित्थादि यदृच्छाशब्देषु शक्तिकल्पनाय कृतः। किन्तु डित्थादिशब्दानां शक्तिरेव नास्ति, तत्र च डित्थोऽयम् इति यत् सङ्केतज्ञानमस्ति तस्मादेव शाब्दबोधः इति स्वीकारे
दोषोद्भवस्य अवकाशे एव नास्ति इति तथा कुतो न स्वीकर्तुं शक्यते इति चेत् तथा सति संकेतज्ञानस्य वृत्त्यन्तरत्वापत्तिः स्यात्। तथा हि घटादिपदश्रवणे सति उदासीन आकाशादीनां बोधविषयत्ववारणाय वृत्तिसहकृतपदजन्यपदार्थोपस्थितेरेव शाब्दबोधहेतुत्वं स्वीकर्तव्यं। तथा च घटपदश्रवणे सति आकाशस्य यथा कथञ्चिदुपस्थितौ सत्यामपि वृत्तिजन्योपस्थितिर्नास्तीति तस्य बोधविषयत्वं वारयितुं शक्यते। एवञ्च प्रकृते संकेतज्ञानादेव उपस्थितिः बोधश्च भवतु इति स्वीकर्तुं न शक्यते। यतो हि वृत्तिज्ञानसहकृतपदजन्यपदार्थोपस्थितेरेव शाब्दबोधहेतुत्वस्य अस्माभिरिदानीमेव श्रुतत्वात्। अन्यथा एवमपि तथा स्वीकारे शाब्दबोधजनक उपस्थितिजनकस्यैव वृत्तित्वम् इति स्वीकृत्य डित्थादिविषये बोधजनक उपस्थितिजनकस्य संकेतज्ञानस्यापि वृत्तित्वं स्वीकर्तव्यं स्यात्। एवञ्च वृत्तिज्ञानसहकृतपदजन्यपदार्थोपस्थितेरेव शाब्दबोधहेतुत्वात् डित्थादिस्थले शक्तिरेव नास्ति अपि तु संकेतज्ञानादेव बोध इति पक्षो वा असङ्गतं स्यात् अथवा संकेतज्ञानस्य वृत्त्यन्तरत्वं वा स्वीकर्तव्यं स्यात् इति अनिष्टप्रसङ्गः। तस्मात् तथा न कल्प्यते इति अयमंशः अद्यतनपाठस्य अन्तिमः चरमः अंशः। सिंहावलोकन्यायेन संक्षेपेण एतावत्पर्यन्तमिदुक्तं पुनरेकवारं श्रावयिष्यामि। विगते पाठे शक्ते स्वरूपं किमिति विस्तरेण चर्चितं। तद्विषये प्रसक्तमतान्तराणामपि चर्चा कृता। पाठेऽस्मिन् तु अङ्गीकृतशक्तेः ग्राहकं किमिति शक्तिग्राहकविचारः कृतः। तस्मादेव हेतोः शक्तिग्राहकनिर्णयः इति पाठस्यास्य शीर्षकञ्च प्रदत्तम्। यद्यपि शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्यादित्यादिकारिकया बहवः शक्तिग्रहोपायाः प्रदर्शिताः सन्ति, तथापि ग्रन्थकृता तावत् घटोऽयं पटोऽयम् इति शब्दार्थयोर्मध्ये यत् तादात्म्यं भासते तदपि शक्तिग्राहकम् इति निरूपितं। तच्च तादात्म्यम् अध्यासमूलकम्। अत्र भाष्यसंवादः कः वर्तते? प्रसङ्गवशात् आधुनिकस्थले किं शक्तिर्वा लक्षणा वा डित्थादि यदृच्छाशब्देभ्यः त्वप्रत्ययान्तवृत्तिः कथं सङ्गच्छते इत्यादि सर्वोऽपि विचारः अस्मिन् पाठे भवता श्रुताः सम्यगवगताश्च इति मत्वा अद्यतनपाठात् विरमामि। नमस्कारः।